ॐ ह्रीं क्लीं श्रीं अर्हं श्री वृषभनाथ तीर्थंकराय नमः। प्रणत मौलिमणि प्रभाणा उद्युत कंदलित पाप तमो वितानम् सम्यक् प्रणम्य जिन पाद युगं युगादा वालंबनं भवजले पततां जनानाम्। संस्तुतः सकल वाङ्मय तत्त्वबोधा उद्भूत बुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्त्रितय चित्तहरैरुदारैः सोष्ये किलाहमपि तं प्रथमं जिनेन्द्रम्। विनापि विबुधार्चित पादपीठ स्तोतुं समुद्यत मतिर्विगतत्रतोऽहम् बालं विहाय जलसंस्थितमिन्दुबिम्बम् मन्यः क इच्छति जनः सहसा ग्रहीतुम्। गुणान् गुणसमुद्र शशाङ्ककान्तान् हस्ते क्षमः सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनकृचक्रम् कोवान्तरीतुमलमम्बुनिधिं भुजाभ्याम्।
तथापि तव भक्तिवशान् मुनीश कर्तुंस्तवं विगतशक्तिरपि प्रवृत्तः प्रीत्यात्मवीर्यमविचार्य मृगेन्द्रम् नाभ्येते किं निजशिशोः परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधामम् तद्भक्तिरेव मुखरीकुरुते बलान् माम्। यत्कोकिलः किल मधौ मधुरं विरोति त्वच्चामृचारुकलिकानिकरैकहेतु संस्तवेन भव सन्तति सन्निबद्धम् पापं क्षणात् क्षयमुपैति शरीरभाजाम्। आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नमिव शार्वर्मन्धकारम्। नाथ तव संस्तवनं मयेव आरभ्यते तनुधियापि तव प्रभावात्। चेतो हरिष्यति सतां नलिनीदलेषु फलद्युतिमुपैति ननोदबिन्दु। तव स्तवनमस्त समस्त दोष तत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी।
नात्यद्भुतं भुवन भूषण भूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किं भूत्याश्रितं य इह नात्मसमं करोति दृष्ट्वा भवन्तमनिमेष विलोकनीयम् अन्यत्र तोषमुपयाति जनस्य चक्षुः पीत्वा पयः शशिकरद्युतिदुग्धसिन्धुः क्षारं जलं जलनिधिरसितुं क इच्छेत् शान्तरागरुचिभिः परमाणुभिस्तम् निर्मापितस्त्रिभुवनैकललामभूत् तावन्त एव खलु ते प्रणवः पृथिव्याम् यत्ते समानमपरं नहि रूपमस्ति वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् संपूर्णमण्डल शशांक कलाकलाप शुभ्रागुणास्त्रिभुवनन्तवलङ्घयन्ति ये
संश्रितास्त्रिजगदीश्वरनाथमेकम् कस्तान्निवारयति सञ्चरतो यथेष्टम् चित्रं किमत्र यदि ते त्रिदशाङ्गनाभ्यनीतं मनागपि मनून विकारमार्गम् कल्पान्तकालमरुताचलिताचलेन किं मन्दराद्रिशिखरञ्चलितं कदाचित् निर्धूमवर्तिरपवर्जित तैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातुमरुताञ्चलिताचलानाम् दीपो परस्त्वमसि नाथ जगत्प्रकाशः नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति नाम्भोदरोदरनिरुद्धमहाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके नित्योदयन्दलितमोहमहान्धकारम् गम्यं न राहुवदनस्य न वारिदानाम् विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतय जगदपूर्वशशाङ्कबिम्बम्
शर्वरीषु शशिनानि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमः सुनाथ निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रैः ज्ञानं यथा त्वयि विभाति कृतावकाशम् एवं तथा हरिहरादिषु नायकेषु तेजः स्फुरन् मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेति किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नन्यासुतं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिम् प्राच्यैव दिग्जनयत् स्फुरदंशुजालम् त्वामामनन्ति मुनयः परमं पुमांस आदित्यवर्णममलं तमसः पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युम् नान्यः शिवः शिवपदस्य मुनीन्द्रपन्था
सांख्यमाध्यम् ब्रह्माण्डमीश्वरमनन्तमनङ्गकीर्तम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः स्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात् धातासि धीर्शिवमार्गविधेर्विधानात् त्वमेव भगवन् पुरुषोत्तमोऽसि त्रिभुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय विस्मयोऽत्र यदि नाम गुणैरशेषैः संश्रितो निरवकाशतया मुनीश दोषैरुपात्त विविधाश्रयजात गर्वैः स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि चैरशोकतरुसंश्रितमन्मयूख आभाति रूपममलं भवतो नितान्तम् स्पष्टोल्लसत्किरणमस्ततमोवितानम् रवेरिव पयोधर पार्श्ववर्ती
सिंहासने मणिमयूख शिखा विचित्रे विभ्राजते तव वपुः कनकावदातम् बिम्बं वियद्विलसदंशुलतावितानम् तुङ्गोदयादृशिरसीव सहस्ररश्मिः कुन्दावदात् चल चामर चारुशोभम् विभ्राजते तव वपुः कलधौतकान्तम् उद्यच्छशाङ्कशुचिनिर्झरवारिधारम् मुच्चैस्तटं सुरगिरेरिव शातकौम्भम् छत्रत्रयं तव विभाति शशाङ्ककान्त उच्चैः स्तुतं स्थगितभानुकर प्रतापम् मुक्ताफलप्रकरजालविवृद्धशोभम् प्रख्यापय त्रिजगतः परमेश्वरत्वम् गम्भीरताररव पूरित दिग्विभागस् त्रैलोक्यलोक शुभ संगम भूतिदक्षः सद्धर्मराज जय घोषण घोषकः सन् खेदुन्दुभिर्ध्वनति ते यशसः प्रवादी सुंदर नमेरु सुपारिजात संतानकादि कुसुमोत्कर वृष्टिरुद्घा गंधोदबिंदु शुभ मंद मरुत्प्रपाता दिव्यादिवः पतति ते वचसान्ततिर्वा
विभोस्ते लोकत्रये द्युतिमतां द्युतिमां क्षिपन्ति दिवाकर निरन्तर भूरि संख्या दीप्त्या जयत्यपि निशामपि सोम सौम्या स्वर्गापवर्ग गम मार्ग विमार्गणेष्टः सद्धर्म तत्व कथनैक पट स्त्रीलोक्याः दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणाम गुणैः प्रयोज्य हेम नव पंकज कुंज कांति पर्युल्लसन नख मयूख शिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्र दत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति इत्थं यथा तव विभूतिरभुजिनेन्द्र धर्मोपदेशन विधौ न तथा परस्य यादृक् प्रभादिन कृतः प्रहतान्धकार कुतो ग्रहगणस्य विकाशिनोऽपि च्युतन्मदाविल विलोल कपोल मूल मत्त भ्रमद्भ्रमरनाद विवृद्ध कोपम् ऐरावताभमिभमुद्धतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानाम्
कुम्भगलदज्ज्वल शोणिताक्ष ताफल प्रकर भूषित भूमिभाग बद्ध क्रमः क्रमगतं हरिणाधिपोऽपि क्रमयुगाचल संश्रितन्ते कल्पान्तकाल पवनोद्धत वह्निकल्पम् दावानलञ्ज्वलितमोज्ज्वलमोत्स्फुलिङ्गम् विश्वं जिघत्सुमिव सम्मुखमापतन्तम् तन्नाम कीर्तन जलं शमयत्यशेषम् रक्ते क्षणं समद कोकिल कंठनील क्रोधोद्धतं फणिनमोत्फणमापतन्तम् आक्रामतिक्रमयुगेण निरस्तशङ्कस् त्वन्नामनागदमनी हृदयस्य पुंसः वल्गतुरंग गज गर्जित भीमनाद माजौ बलं बलवतामरिभूपतीनाम् उद्यत दिवाकरमयूख शिखापविद्धम् त्वत्कीर्तनात्तम इवाशुभिदामुपैति कुन्ताग्रभिन्न गज शोणित वारिवाह वेगावतार तरणातुर योध भीमे युद्धे जयं विजित दुर्जय जेय पक्षास् त्वत्पाद पंकज वनाश्रयिणो लभन्ते
चक्र पाठीन पीठ भय दोलवण बाडवाग्नो रंग तरंग शिखर स्थित यान पात्रास त्रासं विहाय भवतः स्मरणाद्व्रजन्ति भीषण जलोदर भार बुध्नाः शुचान्दशामुपगताश्च्युत जीविताशाः त्वत्पाद पंकज रजो मृत दिग्ध देहा मर्त्या भवन्ति मकरध्वज तुल्यरूपाः कंठ मुरु श्रृंखल वेष्टितांगा गाढ़ं बृहन्निगड कोटि निघृष्ट जंघाः त्वन्नाम मंत्र मनिषं मनुजा स्मरन्तः सद्यः स्वयं विगत बंध भया भवन्ति द्विपेन्द्र मृगराज दवान लाहि संग्राम वारिधि महोदर बंधनोत्थम् तस्याशु नाशमुपयाति भयं भीव यस्तावकंस्तवमिमं मतिमानधीते सृजन्तव जिनेन्द्र गुणैर्निबद्धा भक्त्या मया विविध वर्ण विचित्र पुष्पा धत्ते जनो य इह कंठ गता मजस्रम् तुङ्गमवशासमुपैति लक्ष्मीः